द्विपञ्चाशः सर्गः सर्गं 52 दूतवध निवारणम्। तस्य तद्वचनं श्रुत्वा वानरस्य महात्मनः आज्ञापयद्वधं तस्य रावणः क्रोधमूर्छितः। वधे तस्य समाज्ञप्ते रावणेन दुरात्मना निवेदितवतो दौत्यं नानुमेने विभीषणः। तं रक्षोऽधिपतिं क्रुद्धं तच्च कार्यमुपस्थितं विदित्वा चिन्तयामास कार्यं कार्यविधौ स्थितः। निश्चितार्थस्ततः साम्ना पूज्य शत्रुजितक्रजम् उवाच हितमत्यर्थं वाक्यं वाक्यविशारदः। क्षमस्व रोषं त्यज राक्षसेन्द्र प्रसीद मद्वाक्यमिदं शृणुष्व। वधं न कुर्वन्ति परावरज्ञा दूतस्य सन्तो वसुधादिपेन्द्राः। राजधर्मविरुद्धं च लोकवृत्तेश्च गर्हितं तव चासदृशं वीर कपेरस्य प्रमापणं। धर्मज्ञश्च कृतज्ञश्च राजधर्मविशारदः परावरज्ञो भूतानां त्वमेव परमार्थवित्। गृह्यन्ते यदि रोषेण त्वादृशोऽपि विपश्चितः ततः शास्त्रविपश्चित्त्वं श्रम एव हि केवलं। तस्मात् प्रसीद शत्रुघ्न राक्षसेन्द्र दुरासद। युक्तायुक्तं विनिश्चित्य दूतदण्डो विधीयताम्। विभीषणवच श्रुत्वा रावणो राक्षसेश्वरः रोषेण महताविष्टो वाक्यमुत्तरमब्रवीत्। न पापानां वधे पापं विद्यते शत्रुसूदन। तस्मादेनं वधिष्यामि वानरं पापचारिणम्। अधर्ममूलं बहुरोषयुक्तम् अनार्यजुष्टं वचनं निशम्य उवाच वाक्यं परमार्थतत्त्वं विभीषणो बुद्धिमतां वरिष्ठः। प्रसीद लङ्केश्वर राक्षसेन्द्र धर्मार्थयुक्तं वचनं शृणुष्व। दूतानवध्यान् समयेषु राजन् सर्वेषु सर्वत्र वदन्ति सन्तः। असंशयं शत्रुरयं प्रवृद्धः कृतं ह्यनेना प्रियमप्रमेयं। न दूतवध्यां प्रवदन्ति सन्तो दूतस्य दृष्टा बहवो हि दण्डाः। वैरूप्यमङ्गेषु कषाभिघातो मौढ्यं तथा लक्षणसन्निपातः। एतान् हि दूते प्रवदन्ति दण्डान् वधस्तु दूतस्य न श्रुतोऽपि। कथञ्च धर्मार्थ विनीत बुद्धिः परावरः प्रत्यय निश्चितार्थः। भवद्विधः कोपवशे हि तिष्ठेत् कोपं नियच्छन्ति हि सत्त्ववन्तः। न धर्मवादे न च लोकवृत्ते न शास्त्रबुद्धिग्रहणेषु चापि विद्येत कश्चित् तव वीरतुल्यः। त्वं ह्युत्तमः सर्वसुरासुराणां पराक्रमोत्साहमनस्विनां च सुरासुराणामपि दुर्जयेन त्वया प्रमेयेन सुरेन्द्रसङ्घा जिताश्च युद्धेष्वसकृन्नरेन्द्राः। इत्थं विधस्यामरदैत्यशत्रोः शूरस्य वीरस्य तवाजितस्य। कुर्वन्ति वीरा मनसाप्यलीकं प्राणैर्विमुक्ता न तु भोः पुरा ते। न चाप्यस्य कपेर्घाते कञ्चित् पश्याम्यहं गुणं। तेष्वयं पात्यतां दण्डो यैरयं प्रेषितः कपिः। साधुर्वा यदि वा साधुः परैरेष समर्पितः। ब्रुवन् परार्थं परवान् न दूतो वधमर्हति। अपि चास्मिन् हते राजन् नान्यं पश्यामि खेचरम्। इह यः पुनरागच्छेत् परं पारं महोदधेः। तस्मान्नास्य वधे यत्नः कार्यः परपुरञ्जय। भवान् सेन्द्रेषु देवेषु यत्नमास्थातुमर्हति। अस्मिन् विनिष्टे न हि दूतमन्यं पश्यामि यस्तौ नरराजपुत्रौ। युद्धाय युद्धप्रिय दुर्विनीतौ उद्योजये दीर्घपथावरुद्धौ। पराक्रमोत्साहमनस्विनां च सुरासुराणामपि दुर्जयेन त्वया मनोनन्दन नैऋतानां
युद्धाय तेर्नाशयितुं न युक्ता हिताश्च शूराश्च समाहिताश्च कुलेषु जाताश्च महागुणेषु मनस्विनः शस्त्रभृतां वरिष्ठाः कोट्यग्रतस्ते सुभृताश्च योधाः तदेकदेशेन बलस्य तावत् केचित्तवादेशकृतोऽभियान्तु तौ राजपुत्रौ विनिगृह्य मूढौ परेषु ते भावयितुं प्रभावम् निशाचराणामधिपोऽनुजस्य विभीषणस्योत्तमवाक्यमिष्टं जग्राह बुद्ध्या सुरलोकशत्रुः महाबलो राक्षसराजमुख्यः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 52 सर्गः।